अभिवादनम अत्रो उपस्थितेभ्य सर्वे कलारसिकेभ्य प्रस्तुयति अत्र भवतां पुरतः विष्णुतकताभ्य अवगतं कवी कुलगुरु कालिदास चरितं तदथञ्च पित्रे कुलोत्पन्नस्य कृष्णतनुजनुषः लक्ष्मण शर्मणः कृतिः कालिदास प्रतिभोन्मेष इति रूपकं अभिनेतुं व्यवसितं अस्माभिः जगज्जननी आदिमाया स्वीकारे सिद्धिं संपादयदिति विश्वसिमस्तमा ते कथं न खलु अस्माकं सहधर्मचारिणी अद्यापि नोपतिष्ठति अयि प्रियतमे आगम्यताम् अविलम्बेन रसिकानामेतेषः प्रतीक्षा कारणं मा भूः इयमहम् आगता नाथ इयमहम् उपस्थिता अस्मि नाथ गृहकार्ये व्यग्रत्वात् आगमने ईषद् विलम्बः क्षन्तुम् अर्हसि अधुना को नियोगो अनुष्ठीयतामिति प्रिय अद्य अस्माभिः कालिदास प्रतिभोन्मेषः इति रूपकं प्रयोक्ष्यते यथापूर्वं भवत्याः सहयोगेन एतत् सम्पत्ते यत् आर्या आज्ञापयति अन्यस्मिन् समारोहे गन्तुकामापि अहं भवन् नियोगात् अत्र समुपस्थिता रसिकरञ्जनार्थं युक्तम् आचरितं प्रिये रसिकरञ्जनमेव अस्माकं प्रथमं कर्तव्यं किन्तु प्रिये भवत्याः प्रसाधनं विशेषं विवाद्य प्रतिभाति किमर्थं तदित्यस्ति अस्माकं कौतूहलम् आर्य नाट्यविषयवशात् अधुना कालिदासकाले वर्तमाना अवन्तिदेशवासिनी पुरन्धीरस्मि संवृत्ता तत् किं न ज्ञायते भवता यत् अद्य खलु भर्तृदारिकायाः अवन्तिसुन्दर्याः विवाहमङ्गलं समायोजितमिति तदर्थमेव इदं विशेषप्रसाधनं किमिदं रोचते आर्याय किमेतत् प्रष्टव्यम् अतीव रोचते आर्ये अधिकमनोद्मेवं त्वं प्रतिभासि विवाहमुहूर्तः समीपतरः विवाहस्य आयोजनं महामात्येन अविलम्बेन सम्पादितमिति श्रूयते प्रिये अहं तु एतावदेव जानामि यत् भर्तृदारिकाया वरविषये विशेष अपेक्षया कोऽपि वरः तस्याः सम्मतिं न प्राप्तः अथ एव जरा जर्जरेण महाराज्य चण्डसेनेन तस्याः वरानवेषणे महामात्यः निशितबुद्धिः नियोजिता भर्तृदारिकायाः तेन सह वैमनस्यम् इत्यपि सर्वज्ञातम् अत एव मे कौतूहलं यत् तद्विषये उदासीनः महामात्यः अधुनैव किमर्थं कार्यारतः स्यात् कोप्यस्य कुटिलहेतुः आर्य मया तु एषा किंवदन्त्यपि श्रुता यत् भर्तृदारिकाम् अधिक्षेप्तुं किल महामात्येन विद्याहीनः असंस्कृतश्च कोऽपि युवा वरत्वेन निश्चितः केनापि छलप्रयोगेन भर्तृदारिकायाः स्वीकृतिरपि तेनाधिगता अधुना त्वरया विवाहमङ्गलमपि समायोजितमिति हन्त अहो कुटिलता महामात्यस्य अस्तु तावता असमर्था वयं किं कुर्मः यद्भवति तद् द्रष्टव्यं मिष्टान्नमित्रे जनः वयं केवलं मिष्टान्नमिच्छामः तदेपि आवां तावत् तत्रैव गमिष्यवः क्षन्तव्यहम् आर्य मिष्टान्नस्मरणेन भवतः मुखं लालायितं दृश्यते किन्तु तद् विवाहानन्तरमेव लप्स्यते प्रथमं तावत् विवाहमण्डपं गत्वा नवदम्पतीं प्रति शुभाशंसनं कर्तव्यम् बाढं एषैव प्रथमः कल्पः अये विवाहविधि प्रारब्धा एव विवाहमन्त्राः श्रूयन्ते तदेहि प्रिये विवाहमण्डपम् उपतिष्ठावः भर्तृदारिकायाः चिरप्रतीक्षितः विवाहस्तु अद्य सम्पन्नः महामात्येन स्वयम् उपानीतस्य युवराजस्य प्रसूनायुधस्य मदनतुल्यरूपवैभवेन मोहिता इव खलु भर्तृदारिका यत् प्रष्टव्यं तदपि विस्मृतमिव यत् किमपि पृष्टं तस्य समाधानमपि युवराजसुहृदा एव कृतम्
भर्तृदारिकया तदैव अभिमतेन युवराजेन सह तस्याः विवाह मङ्गलमपि अद्य सम्पन्नम्। भर्तृदारिकाम् अधुना पश्यामि। हला भर्तृदारिके, युवराजं प्रतीक्षसे ननु? अचिरादेव आगमिष्यति कुमारः, सज्जा भव स्वागतार्थम्। हला मदनिके, विस्मयकरोऽयं योगः। दिनत्रय एवाहम् अनुरूपं वरं प्राप्य परिणितास्मि इत्यर्थे नाद्यावधि अहं विश्वसितुं शक्ता। सफला मे मनोरथा। किन्तु आर्यपुत्र किमर्थम् अद्यापि नागमिष्यति? भर्तृदारिके, विवाहकौतुकानन्तरम् आयोजिते कविगोष्ठी प्रसङ्गे बहुतरः समयो व्यतीतः। हन्त, नवपरिणिताहं तत्रोपस्थातुं न शक्ता इति महान् मे विषादः। ननु एतावता समयेन कविगोष्ठी अवसितेव स्यात्, तत् अद्यापि किमर्थं नागमिष्यति आर्यपुत्रः? नूनम् अतीव उत्कण्ठिता भर्तृदारिका आर्यपुत्रस्य दर्शनार्थम्। हला भर्तृदारिके, ननु अलम् अनया अधीरतया, सः आगमिष्यति एव अचिरात्। इति तो कुमारः। आर्यपुत्र आगत इति तर्कयामि। सोत्कण्ठ मानस धीरेण भव्यम्, स्थिरेण भव्यम्। युवराज प्रसुनायुध, महामात्याज्ञया अद्ययावत भवता मित्ररूपेण अभिहितं मया। भवत्कृते भर्तृदारिकाया प्रश्नानामपि चतुराणि प्रत्युत्तराणि प्रदत्तानि। अतः परं कार्यं भवतस्य असाह्येन अनुष्ठेयं स्यात्। साधयामि तावत्। कतोऽयं महामात्येन नियोजितः कृतकसहाय यत् सत्यम्, एतावत् काल्यपर्यन्तं मे अनेनैव लज्जारक्षणं कृतम्। अधुना तु सत्त्वपरीक्षाप्रसङ्गः। कालीमाता, कृपां करु, देहि बलं निर्वर्तयतु इमं प्रसङ्गम्। दारिके, प्रिये, अहं विलंबितः, किं भवति रुषिता, क्षमां याचामि। अशुद्धं भाषते आर्यपुत्रः, रुष्टा इत्यत्र रुषिता, तथा च याचे इति वक्तव्ये याचामि इति निगदितम्। संभ्रमः स्यात्, अथवा प्रदेशभाषा वैशिष्ट्यं वा, स्यादिदं तथा। प्रणमामि प्राणनाथ, चतुरसुहृदाः सह वार्तालापः विलम्बकारणम् इत्यपि साहजिकमेव। नाथः स्वपत्नीं स्मरतीत्येव अनन्तमिति मन्ये। अथ किम् अथ किं, निकटतमः सः सुहृद्, तेनैव मम लज्जारक्षणं कृतम्। ननु सर्वतः साहाय्यकृतिमिति कथ्यते। सत्यम् अज्ञाति वायं पुरुषः प्रतिभाति। प्राणेश्वर, भवतां प्रथमदर्शनसमये सुष्ठुपरिचयो न जातः, भवतां दूरस्थराज्यविषये विशेषं ज्ञातुमिच्छामि। राज्यं? कीदृशं राज्यं? कस्य राज्यं? आम् आम्, अस्माकं राज्यं नु, तत्तु गोपराष्ट्रम्, अतीव दूरं, दुर्गमं प्रदेशेन विद्यालयनं शक्यम्, अतः अहम् अनधीतः। किं, नायं पुरुषः विद्यासम्पन्नः यथा मयानुमितम्? तेन हि युज्यते स्य भाषादोषः। हन्त, वञ्चितास्मि खलु अस्य रूपवैभवेन। मेधाविनां किमशक्यम् आर्यपुत्र? भवतां बुद्धिसामर्थ्येन वेदवेदाङ्गानि, चतुर्दश विद्या, चतुष्षष्टिकलाश्च लीलया समधिगता इति मन्ये। अथ किम् अथ किम्, वेदाङ्गाता वेदाङ्गान्यपि दृष्टानि, चतुर्दशी विद्याविषये श्रुतं, चतुष्षष्टिकलाविषयेऽपि श्रुतमेव। किं श्रुतमिति?
तन्निश्चये नैवायमानधीत एव इदं तावत् पृच्छामि आर्य कियत् विस्तारं भवतां राज्यं कियत् संख्यो वा प्रजासमूहः आह मृतोऽस्मि प्राणावे कण्ठगतः राज्यं तु मया नैव दृष्टं किं संख्या का प्रजा इति वक्तव्यं भूरिदेनुकता तस्य गो संख्यां कथयामि नु बहु विस्तार राज्यम अस्माकं बहु संख्या का प्रजा बहुविधि सैन्यमपि अस्ति वचने दृढ़ता न प्रतीयते सर्वमपि संदिग्धं किमपि कैतवमिव मे प्रतीयते मे भवतु सत्यं तु मया ज्ञातव्यमेव एवमेव वदामि आर्य अद्यतनः विवाह समारोहः सुष्ठुतया सम्पन्नः अथ श्वः परश्वो वा स्वराज्यं प्रति प्रस्थातव्यमिति प्रार्थये प्रस्थानं कुत्र प्रस्थानं अत्रैव निवासो युज्यते साम्प्रतं कतिचित् दिनानन्तरं तद्विषये विचारश्च वा तन्निश्चये नैवात्र कपटनाटकमेव विद्यते रूपमस्य पुरुषस्य शोभनं किन्तु गुणास्तु नैव तदनुसारिणः न विद्या न च संस्काराः प्रतीयन्ते हा दैवहतक केन का पुरुषेण सह मे संयोगः कृतस्त्वया आरे कस्मिन् गहने विचारे व्यग्रासि त्वं किमर्थं भावा प्रश्नः अद्य आवयोर्विवाह प्रथमरजनी मधुयामिनी तत् किमनेन कालापवेन किमिभीतमार्येण मधुयामिनीति तत् किमिप्सितमार्येण श्रोतुमिच्छामि तावत् किं कुर्यात् किं वदामि अधुना श्रान्तोऽस्मि अधुना तु स्वपितुमिच्छामि अधुना तु मम सन्देहः निश्चये परिवर्तितः आर्य सत्यं वक्तव्यम् खड्गम् कोऽसि भवान् युवराजो वा अन्य कोऽपि वा भवतो वचनेषु सत्यस्य लेशोऽपि न प्रतीयते मे वद अपेक्षेमोऽयम् अस्माकं क्षणमत्र स्थान्तुं नेच्छामि राजकुलीना वयम् अयमं गच्छामि तिष्ठ कापुरुष कुत्र यासि मां वञ्चयित्वा सत्यं वक्तव्यं कस्त्वमिति केन वा नियुक्त इति अन्यथा अन्यथा ध्रुवं प्राणैर्वियुज्यसे क्षन्तव्यं भर्तृदारिके नाहं राजकुमार अहं कश्चित् दरिद्रौ गोपयुवास्मि गोपयुवा नाम तर्हि कथमेतादृशे साहसे प्रवृत्तः स्वप्राणान् अगणयन् प्रलोभनात् प्राणभयात् च अहमस्मिन् कार्यग्रहणे प्रवृत्ता कुतः प्रलोभनम् कस्माच्च प्राणभयन्ते महामात्यतो महामात्र सेवद कपटनाटकम् न मे कोऽपि दोषः क्षमामहत्याहं जनः तातचरणानां जरा झरझरतया महामात्येति विश्वासाच्च तस्य कुटिलहेतुः सिद्धिं गतः किन्तु नैतत् सोढुं शक्नोमि दुःसहेयं वञ्चन गच्छ रे गोपयुवक त्वन्मुखदर्शनमपि मे असह्यम् अपेहि तावत् गोपसमाजेऽपि मे न स्थानमधुना कुत्र अहं गमिष्यामि भर्तृदारिके गम्यतां यत्र कुत्रापि विपुलेयं पृथ्वी नार्हसि दर्शयितुं मुखमपि यावत् पाण्डित्यं यशश्च नाधिगमिष्यते त्वया गम्यतां गम्यताम्
परिभ्रमंसा प्रासादान निरस्तः किं कर्तव्यं नैव ज्ञातुं शक्तः। देवी मनन्न भावं शरणं प्राप्तः, देवी मनन्न भावं शरणं प्राप्तः, देवी मनन्न भावं शरणं प्राप्तः। काली माता, देवी दयावती भवत् कृपाया, वर्षावंकुरु दीनेस्मिन् वितरतु भवती विद्यां प्रज्ञां प्रतिभां दिव्यो नमेश करीं, यदि न करोषि कृपां जननित्वं दुःखो पहतः किं कुर्यां, वत्पुरतोऽहं त्यजामि प्राणान् नहि मे संसारे सारम्, नहीं मैं संसारे सारम। काली माता, वत्स तिष्ठ। वत्स तवानन्य भक्त्या अहम अतीव प्रसन्ना अस्मि, न मे भक्तः प्रणश्यति अलम विचारेण त्यज नैराश्यम्, मम प्रसादेन अतः परम ते आत्मशक्तिर्जागरिता भविष्यति, तता अविरत परिश्रमेण त्वं सर्व विद्या पारंगतः दिव्य प्रतिभाशाली कविर् भविष्यसि इति ते वरमहं ददामि। कालिदास इति नामना विश्रुतो भविष्यसि। कल्याणमस्तु ते। नासिद्धजो नो व्योमापरो यत् किमावरीवः कुहकस्य शर्मन्, अम्बः किमासित् गहनं गभीरम्। धर्म धर्म यथोर्णनाभिः सृजते गृह्णते च, तथा क्षरात् संभवति विश्वम्। अर्थ अर्थ काम काम मोक्ष मोक्ष कल्याणमस्तुते। माणिक्य वीणामुपलां लयन्ती मदालसां मञ्जुलवाग विशेषां, माहेन्द्ररत्नं हृदिकोमलाङ्गे मातङ्गकन्यां मनसा स्मरामि, मातङ्गकन्यां मनसा स्मरामि। हृदय हृदय लाधकरं यत् अभिज्ञानशाकुन्तलनाट्यम्, ननु कालो हि परमौषधम् इति कथ्यते, किन्तु मम व्यथायां कालौषधमपि अपर्याप्तमिति सिद्धम्। विवाहदिनात् अनुतापाग्नौ दह्यमानाहं वराकि, स कदापि प्रत्यागच्छेत् इत्याशया यत् प्रतीक्षणम् अनुतप्यमाना अस्मि।
सतु नैव प्रत्यागतः मम अनुतापः अधिकमेव तीव्रताम् आप्नोति। हन्त विधिविलसितमेतत्। भट्टिनी केष्वपि दुःखदेषु विचारेषु व्यग्रेव दृश्यते। तस्याः दुःखम् अपनयन्ती सुवार्ता एषा त्वरितमेव निवेदयितव्या मया। जयतु भट्टिनी, सुवार्तामेकं निवेदयितुमिच्छामि। का शुभवार्ता मदनिके? मम मन्दभागिन्याः कृते स्याद्वा काचित् शुभवार्ता। अलं विषादेन भट्टिनी, एषा वार्ता तु विशेषा एव। यद्वियोगे नाद्यावधि परीक्षीणात्र भवति, सः भवत्याः भर्ता कविराज कालिदासः इमां नगरीं प्रति सम्प्राप्त इति श्रूयते। किं सत्यमुच्यते त्वया मदनिके? सत्यमेव प्रत्यागतो मे भर्ता इयत् कालानन्तरं दिष्ट्या मां स्मरति नाथः। निश्चयेन स आगच्छेदेव मां द्रष्टुम्। ननु आगच्छति न वा? आशङ्काभिर्व्याकुलमिव मे मनः। अलं भयेन शङ्कया वा? ध्रुवमेव आर्यपुत्रः भट्टिन्याः दर्शनार्थमेव आगच्छति, ननु तेनैव हेतुना सम्प्राप्त इति तर्कयामि। मदनिके, कोऽयं कोलाहलः श्रूयते? कविराजः सम्प्राप्तो ननु? अथ किं, भवती कविराजः एव राजवीथ्यां गच्छति। हृष्टचेतसो नागरिकास्तं पुष्पमालाभिः सम्मानयन्ति, जयशब्दं च व्याहरन्ति। स एषा स्मितवदनो कविराजः दृष्टः अधुना। अहो रमणीयं रूपम्, अहो वैभवम्। हृदय किमुत्ताम्यसि? धीरं भव, सिद्ध्यति ते चिरकाङ्क्षितम् अचिरादेव। मदनिके, कुत्र खलु भर्ता प्रतिष्ठते? भट्टिनी, प्रासादोन्मुख एव कविराजः दृश्यते। वरधस्व देवी, सफलं ते तपः, अवसिता ते प्रतीक्षा। अयम् आर्यः अत्रैव आगच्छति, स्वागतार्थं सज्जा भव। दिष्ट्या सफला मे मनोरथा। कथं नु मया सह व्यवहरेत् आर्यः? रोषेण, प्रीत्या वा? क्षमितो वा मम पूर्वापराधः? आशङ्काभिर्व्याकुलमिव मे चेतः। मदनिके, सम्भ्रान्तास्मि खलु सम्प्रति? भट्टिनी, अलं सम्भ्रमेण, राज्यस्वामिनी खलु भवति, तत्सदृशं व्यवहर्तव्यं, न युक्तं विकारदर्शनम्। हला मदनिके, युक्तमुक्तं त्वया, तदेवानुतिष्ठामि, त्वं तावदन्तर्गृहे तिष्ठ, यदुचितं तदेवाचरिष्यते मया। यथा ज्ञापयति भट्टिनी। अस्मिन् प्रासादे पदन्यासात् मत्पुरतः मूर्तिमान् सबोधातः अस्यां किमपि परिवर्तनं न प्रतीयते। सर्वे बन्धास्तु तदैव खण्डितानया, अधुना तु केवल उपोचारेणैव व्यवहृतम्। जयतु देवी। राजाधीश्वरी कालिदासोय प्रणमति। कथं राज्याधीश्वरीति सम्बोधनं? प्रणमामि प्राणनाय। किमर्थमियम् औपचारिकता? प्रथमं तावत् अहं भवतः पत्नी, तदनन्तरमेव राज्याधीश्वरी अस्मि। रज्जुरज्वलिता, वलितमपि शीतलमेव दृश्यते।
न समीचीनं भवत्या वचनं पत्नी तु पूर्वमासीत भवति अधुना केवल अवंती राज्ञी एव उद्वेग भरात पूर्वं निष्कासितो भवान् भवनान्वय तदर्थं अद्यावधि रुष्टोनु रोषा रोषा किमर्थं निष्कासनं तु भवत्या अनुग्रह एव अलम् उपरोधेन पूर्वमेव दुःखिताहं नाधिकं दुहितव्या आरे यदि दुःखं तर्हि भवत्येव तत्कारणम् अन्यच्च मम वचनं नैव उपरोधपरम् कथं तर्हि निष्कासनम् अनुग्रह इति उच्यते तेनैव खल्वहं कालीमाता कृपाभाजनं जाता विद्वत्त्वं कवित्वं चाधिगतवान् अस्मि आत्मश्लाघास्मिन् वचने अनुभूयते तावत् पश्यामस्य प्रतिभाविलासम् आर्य श्रुतपूर्वा मया भवतः कीर्ति अस्ति तावत् अस्मत्कृते कापि नूतना रचना अस्ति कश्चित् वाग्विशेषः अस्ति कश्चित् वाग्विशेषः प्रेमिका अधुना विदुषी संवृत्ता तर्हि प्रतिभाविलासमेव दर्शयामि आर्यस्तावत् विचारमग्नः इव दृश्यते नैव तथा भवति विचारस्तु अयमेव यदि पूर्वरचितवाग्विशेषः कर्तव्या कापि अधुनैव काव्यरचना इति नूतना रचना अधुनैव क्रियते भवत्या प्रश्नांगतेन अधुनैव नूतनां काव्यरचनां करोमि प्रश्नपदानुसारिणी रचना अधुनैव क्रियते ननु भवती शिवपुत्र कार्तिकेया स सम्भूतिम् अधिकृत्य काव्यं चिकीर्षितं मया तस्यारम्भम् अस्तीति भवत्या प्रश्नस्य प्रथमपदेन करोमि अस्त्युत्तरस्याम दिशि देवतात्मा हिमालयो नाम नघादिराजः पूर्वापरो तोयनिधिमगाय स्थितः पृथिव्या इव मानदण्डः अहो शीघ्र कवित्वं रचनायाश्च सुभगत्वं पृथिव्या मानदण्डः हिमालयः इति भव्ययं कल्पना कश्चित् विरह यक्षः घनागमे व्याकुलः प्रेतमा प्रति मेघमेव दूतरूपेण प्रेषयति अपूर्वकल्पना अस्मिन्नेव विषणे मम मनसि प्रस्फुरिता अतः भवत्या प्रश्नस्य द्वितीयपदेन मेघदूतकाव्यात् प्रारम्भः कश्चित् कान्ता विरह गुरुणा स्वाधिकारा प्रमत्तः शापेनास्तं गमितमहिमा वर्षभोगेन भर्तु यक्षश्चक्रे चनकतनया स्नानपुण्योदकेषु स्निग्धच्छाया तरुष वसति रामगिर्याश्रमेषु अहो अपूर्वं कल्पनायाः सौन्दर्यञ्च रचनायाः कविशिरोमणे भवतामेतत् काव्यं सरदयैः शिरसि धारयिष्यते इति विषये न मे कोऽपि सन्देहः भवत्या प्रश्नस्य एकपद्म अवशिष्टं वाग्विशेष इति सूर्यकुलोद्भवं रघुवंशं वर्णयितुं काव्यं चिकीर्षितं मया वागर्थाविव संपृक्तौ वागर्थौ प्रतिपत्ते जगतः पितरौ वन्दे पार्वती परमेश्वरौ अहो कवित्वं अहो प्रतिभाविलासः भर्ता लज्जितास्मि खलु यत्तदा भवितोर्हतां नाभिज्ञातवती अहमिति अपराधिनी अहं यत्तदा प्रभृति अहर्निशम् अनुतप्यमाना अस्मि उदारतया क्षन्तव्याः नेच्छामीदं राज्यं न च वैभवं भवच्चरणौ एव मम शरणं शान्तं पापं नैतदुचितमारे अलं क्षमायाचनया पूर्वमेव उक्तं भवत्या यद् एव कारणात् न तादृशः यशः विद्वत्ता काव्यप्रतिभा अधीक्तेति अतः त्वमेव मम गुरुस्थानी इति मन्ये गुरुरिते अत्यादरेण प्रणमति अत्र भवत्या किन्तु पत्नीरूपेण स्वीकरणम् असम्भवमेव मामैव कथयतु नाथः अपराधक्षमापनेन अत्र भवान्
मां पत्नीत्वेन स्वीक्रियात् इत्याकांक्षायैव यत् कालपर्यन्तं प्रतीक्षितं मया। अधुना तु एतेन कठोरवचनेन नूनं मम मनोरथेषु वज्रपातः इव सञ्जातः। भवतां गुरुस्थानम् अधिष्ठातुं नैवार्हामि अहम्। स्वीकरणेन सनाति करोतु भवान्, इमां जायामिति प्रार्थये। सर्वथैव असम्भवमिदं भवतु, न मयेतद् रोषणेच्छति। पूर्वमेव आवयोर्विवाहसमये न तादृशः कोऽपि भावबन्धः समुत्पन्नः, तत्पूर्व भवत्या अहं निष्कासिता। अतः पत्नीत्वेन स्वीकरणं खलु आत्मवञ्चनमेव स्यात्। भवत्या पुनरुपि गुरुरूपेणीमेव वन्देऽहम्, किन्तु पत्नीरूपेण स्वीकरणम् असम्भवमेव, अतः क्षन्तव्योऽहमत्र भवत्या। अयि दैवः तक, कामपि आशां दर्शयित्वा पुनरपि निष्ठुरः प्रहारः कृतस्त्वया। यत्यायाः प्रतीक्षाया अनन्तरमिदमपि सोढव्यं मया। भोः कविवर, स्वकाव्येषु तु भवता प्रणय भावना नितान्तरमणीयतया वर्णिता। सत्वं कथमीदृशो निष्ठुरो भवितुमर्हसि? दाम्भिकः खलु भवान्, यो विगणयसि मम प्रेम भावना। शपामि त्वां यत् मम प्रेम्णः अस्वीकारस्कुर्वतस्तव मृत्युरपि स्त्रीकारणादेव भवेदिति। स्त्रीकारणादेव भवेदिति। मम अगतीक्ता न ज्ञात्वा पुनरुपि क्रोधोग्रेण शप्तवदण्डिता एव मनया। भवतु, इयमेव भवितव्यता भवति, अयमपि अनुग्रह इत्येव मन्ये। भवत्या मम गुरुस्थाने प्रतिष्ठापिता, अतः गुरुशापमपि अहम् अनुग्रहरूपेण एवं स्वीकरोमि। स्वस्ति भवत्ये, साधयामि तावत्। इतः परम् आमरणं तव नाम जप एव मे भागधेयम्। तव नाम जप एव मे भागधेयम्। कथं विचित्रा दैवगति सा गा पा पा धा गा पा पा गा पा गा गा सा नी सा गा पा पा धा धा नी नी सा नी नी धा पा पा गा पा।
जाना मित्र अतः स्वपरिचय दातुं नैव युक्तं बाड एवं भणामि भद्रे तु हि नांशुः सार्थवाह इति मे नाम देय अतः उत्तरतो विद्यमान भारत देशात् आगतोह वाणिज्यं मे वृत्ति काव्य रचना च रुचि विषय अतः नृत्य प्रयुक्तं गीतं परिचितं प्रतिभाति युज्यते आर्य अत्र भवान् भारतीयः अतएव नृत्यगीतं परिचितं प्रतिभाति भारतवर्षीयस्य कविवरेण्यस्य कालिदासस्य कृति ऋतुसंहारमिति काव्यं भवता श्रुतपूर्वमेव स्यात् तस्मिन् यत् शरदवर्णनं तदनुसारं रचितं इदं नृत्यानुकूलं गीतं ननु अत्रापि कालिदासकाव्यं बहुमन्यते इतिदं संतोषास्पदं भवतु भद्रे जानामि कालिदास कवि तस्य काव्यं च अतः नृत्यपयुक्तं गीतं परिचितं मे प्रतिभाति भवादृशस्य भारतीयस्य गमनेन महान् मे प्रमोदः अस्माकं भर्ता सिंहलराजकुमारसेनः कालिदासस्य मित्रं काव्यरसिकेन महाराजेन सम्प्रति समस्यापूर्तिरेका आयोजिता अस्ति का नाम समस्या महाराजेन उपस्थापितः समस्या तु ईदृशी आर्य कमले कमलोत्पत्तिः श्रूयते न तु दृश्यते भृशं प्रयतमानोऽपि समाधानमस्य कर्तुं न शक्नोम्यहम् कमले कमलोत्पत्तिरिति एवमेव भद्रे सुकरमस्य समाधानम् कमले कमलोत्पत्तिः श्रूयते न तु दृश्यते बाले तव मुखा भोजा कथमिन्दीवरद्वयम् आर्य अतीव शोभनम् सत्यं भवान् अत्र भवान् तु कालिदासेन तुल्यः प्रत्युत्पन्नमतिर् कविरिति अवधारयामि सत्यं अतीव सुभगेयं समस्यापूर्तिः अरे अपि शोभनेय समस्यापूर्तिः आ अहमेव तावत् श्वः महाराजमुपसृत्य पठिष्यामि जानामि सोपि भारतीयस्य एकस्य कवित्वशक्तिम् किम् भवान् स्वयमेव राज्यसभायां मेषां पठिष्यति आम् अथवा युक्तमेव एतत् भवानेव पारितोषिकम् अर्हति अन्तः इयं समस्यापूर्ति मया किं न विरचिता मन्दभागिनी चतुरिके छिन्नं तव हस्तात् पारितोषिकं त
तदनुसारी बहु कांक्षितं राजनर्तकी पदम् अपि गतमेव। किमत्र कुर्याम्? मम इष्टसिद्धि मार्गे अयं पथिक एव कंटकः। किमिति तं निरस्य इष्टं न साधयितव्यम्? एवमेव कार्यम्। आर्य, भवतः अद्भुत प्रतिभा विलासेन द्विगुणितो मे आदरः भवत् विषये। अतोऽहं प्रार्थये यदत्रैव विश्रामः कार्यः यावत् प्रभातसमयः, तदनन्तरं राजसभां गत्वा काव्यं पठनीयं, पारितोषिकं च अपि अधिगन्तव्यम्। कीदृशी आतिथ्यशीलता एतत् देशवासीनाम्! अज्ञातपथिकोऽपि आश्रयं लभते। भद्रे, अतीव उपकृतोऽस्मि, अतीव श्रान्तोऽस्मि, अतः पर्यङ्के मुहूर्तं विश्राम्यामि। आर्य, अनुगृहीता अस्मि, सुखेनैवात्र विश्रामः कार्यः। दिष्ट्या सफलो मे मनोरथः, यावदयं सुप्तः तावत् कुम्भीरकम् आहूय घातयामि एनं, ततो अविलम्बेनाश्च दाह संस्कारमपि कारयामि किरिन्दीतीरे। अज्ञातः पथिकोऽयमिति केनापि न ज्ञायेत् तस्यानुपस्थितिः। ततः प्रभाते महाराजसकाशं गत्वा काव्यं पठामि, पारितोषिकं, ततश्च राजनर्तकी पदमपि ध्रुवं प्राप्स्यते। साधु चतुरिके साधु, स्वनाम सदृशं योजितं त्वया। सुखं स्वपिः आर्य, सुखं स्वपिः। सम्प्राप्तासु समस्यापूर्तिषु काचिदपि भवते न रुचिता इति दृश्यते। नैवेति मे अभिप्राय। जयतु जयतु महाराजः। स्वस्त्यस्तु ते। चतुरिके, किमत्रं प्रातरेव दर्शनं प्रार्थितं? समस्यापूर्तिं निवेदयितुम् इच्छामि भर्तः। बाढं उच्यताम्। भर्तः, कमले कमलोत्पत्तिः श्रूयते न तु दृश्यते, इत्यस्याया समस्याया इयं पूर्ति रुचिता। बाले तव मुखाम्भोजात् कथमिन्दि वरद्वयम्? साधु साधु चतुरिके साधु, सुभगेयं रचना। स्मारयति मां प्रियवयस्य कालिदासम्। अमात्य, भवता कोऽभिप्राय? महाराज, रहस्य किञ्चित् वक्तुम् इच्छामि। तथा भवतु, चतुरिके अन्यस्मिन् कक्षे प्रतीक्षस्व। यथा आज्ञापयति भर्तः। अमात्य, उच्यताम्। महाराज,
काव्यं तु इदम् उत्कृष्टमेव, किन्तु नैतत् चतुरिकाया बुद्धिवैभवम् इति मन्ये। अन्यच्च काव्येऽस्मिन् प्रयुक्तेन बाले इति पदेन अस्य रचयिता कोऽपि पुरुषः स्यात् इत्यपि प्रतीयते। समीचीनं भवद्वचनं, पृच्छामस्तावद् चतुरिकां। जयतु भर्ता। स्वस्त्यस्तु ते। एक्ष्णायुध, किं ते संभ्रमकारणं? भर्ता, किरीन्दीतीरे श्मशाने कस्यापि मृतपथिकस्य दाहसंस्कारः गणिकाहस्तकेन कुम्भीरकेन सम्पत्स्यते। हत्याशङ्काया निर्धमस्माभिः तत्कार्यं भर्तुरादेशप्रार्थये। अमात्य, अन्विष्यतामेतत् कारणं। महाराज, चतुरिकया पठितं काव्यं तेनैव पथिकेन कृतं स्यादिति मन्ये, यतः कुम्भीलकः गणिकाया हस्तकः। पारितोषिकलोभवशाद् तयैव सः घातितः स्यात् इति मे मतिः। निर्दोषयं भवता तर्कपरम्परा, चतुरिकामेव तावद् पृच्छामः। कः कोत्र भो? प्रेष्यतां प्रतीक्षन्ति चतुरिका। महाराज, जयतु भर्ता। चतुरिके, सत्यं वक्तव्यं, कस्य तत् काव्यमिति? अन्त महाराजस्य कोऽपि संशयः सञ्जातः। विश्वसितव्यं भर्ता, ननु ममैव रचना। चतुरिके, यः भवत्याः सदने नृत्यगीतप्रसङ्गे आसीत् कोऽपि पथिकः उपस्थितः? अन्त यस्या शङ्का तदेव पतितम्। आर्य, आसीत् कोऽपि पथिकः उपस्थितस्तदा, परन्तु नृत्यावसाने स तु निर्गतः। गतः? कुत्र गतः? स्वर्गं वा प्रेषितस्त्वया? अम्मो, स्वकाव्यं तुभ्यं समर्प्य गतो वा? चतुरिके, सत्यं वक्तव्यम्। किमिदम् उच्यते आर्येण? पथिकः गतः, ननु ममैव रचना। चतुरिके, तस्य पथिकस्य मृतशरीरम् अधुना किरीन्दीतीरे दाहसंस्कारं प्रतीक्षते, त्वमेव तन्मृत्योः कारणम् इत्येतत् स्पष्टमेव, एतदेवं न वा? निष्फला कुम्भीलकस्य योजना प्रतीयते, किमत्र कुर्याम्? उच्यताम्! क्षम्यताम् महाराज, क्षम्यताम्, अपराधिनी अहम्। पारितोषिकद्रव्यलोभात् मयैव घातितः पथिकः। तस्य काव्यमपि पठितं भवत् पुरतः स्वीयमेवेति। क्षम्यताम् महाराज, क्षम्यताम्। निर्दयकणिके, रूपन्ते सुभगम् अप्सरसैव, हृदयं तु क्रूरं कृकस्यैव। शतवारवदण्डो पितौ अपराधस्य अपर्याप्त एव इति मन्ये। न महाराज, न महाराज। केवलं स्त्रीत्वादेव आमरणकारामासे स्वापराधस्य पश्चात्तप्ता भविष्यसि, सा एव ते निष्कृती भवितुम् अर्हति। महाराज, काव्येऽस्मिन् दृष्टेन प्रतिभाविलासेन प्रियवयस्य कालिदासः स्मारितः इति भवतो उक्तम्। ननु यं मे आशङ्का यत् सः पथिकः कालिदास एव स्यान्नु, यतः तस्य आगमनं भवता अपेक्षितम्। अभत्य, एतेन तव विचारेण मम हृदयेन ननु वज्रपात इव जात। अविलम्बेन यत्र गमिष्यावः संशयनिवृत्त्यर्थं, चतुरिकापि आगच्छतु तत्र अभिज्ञानार्थम्। अमात्य, त्वरया किरन्दीतीरे गन्तव्यम्। यथा ज्ञापयति महाराज। तीक्ष्णायुध महाराज। तिष्ठतिस्तरे दुरात्मन का पुरुष, तव एकोऽपि पदन्यासः त्वां स्वचितां प्रत्यैव नेष्यति। अयि, स्वयं महाराजः, अमात्यश्च, चतुरिकामपि पश्यामि, तर्हि हतोऽसि कुम्भीलक। जयतु भर्ता, प्रणमामि अमात्यवरम्। किमत्र आरब्धम्? कस्यं चिता? कोऽसि त्वं? कुम्भीलकोऽहं भर्ता,
अनाथमेतत् पथिकशमं मार्गे पतितं दृष्ट्वा तस्य आत्मनः सद्गतिकांक्षया दाह संस्कारस्य पुण्यकर्म आरब्धं मया। पुण्यकर्म नाम नृशंस त्वन्मुखे पुण्यकर्म इति वचनं न शोभते, सर्वं सत्यं पूर्वमेव निगदितं चतुरिकया। अंधकारेऽपि कृतं पापकर्म नैव निगुह्यते इत्येतत् सत्यमेव नराधम। क्षम्यतां महाराज, चतुरिकया कृतमिदं, अहं तु केवल साधनभूता, क्षन्तव्यहं भर्ता। तूष्णीं भव, प्रतीक्षस्व यावत् तव निर्णयः क्रियते। सम्प्रति शवस्य एतस्य अभिज्ञानं प्रथमं कर्तव्यम्। कालिदास, मम प्रिय सुहृदः कालिदासस्यैव एतत् पार्थिव शरीरं। समाश्वसिः महाराज, समाश्वसिः, समाश्वसिः। रे दैवतकनिष्ठुरं प्रहृतोऽस्मि त्वया। लौकिक प्रतिभावता महाकवये इन्द्रशोभन्ता, सोऽपि कणिकाया धनलोपवशात्। कथं विचित्रेयं दैवगति। शोकं वृथा मा कृथा महाराज, शोकं वृथा मा कृथा। अत्र अहमेव कारणीभूत इति मन्ये। यदि मया प्रियवयस्योऽत्र आहुतो न भविष्यत्, तादृशिवा समस्या पूर्तिः नायोजिता भविष्यत्। तर्हि एतादृशं मरणं मम प्रियवयस्यो न प्राप्स्यत् इत्येवाद्य चिन्तयामि। मत्ते कालिदासेन विना नाहं जीवितुम् इच्छामि। कालिदास समाश्वसि, शोकं वृथा मा कृथा। न मे जीवने कापि रुचि अवशिष्टा। शोकं वृथा, ओ यस्य अयमहम् आगच्छामि त्वयातः। नो प्रज्वालयतां चितां तावत्, अहमपि तस्यामेव चितायां स्वात्मानम् अग्निसात् करोमि। कालिदास अलं शोकेन महाराज, भवतः प्राणत्यागेन न किमपि सिद्ध्यति, भवितव्यता एव एषा। पत्न्या भवनान् निष्कासितस्य पुनरपि अस्वीकरणात् तैव अभिशप्तस्य कालिदासस्य स्त्रीकारणात् मरणम् इत्यैवेषा भवितव्यता आसीत्। तस्याः पतिव्रतायास्तु मुखे आमरणं कालिदासस्यैव नामधेयमासीत्। अतः अनिवार्येऽस्मिन् भवितव्यतार्थे शोको न कर्तव्यः। अपि च एतादृशः दिव्यविभूतयः पार्थिवशरीरे पञ्चत्वं गतेऽपि यशश्शरीरेण अमृता भवन्ति। अतः तस्य कालिदासस्य काव्यपरम्परा अस्मिन्नपि प्रदेशे अक्षुण्णतया प्रवर्तनीया इत्येव भवतो जीवितकार्यो स्यात् इति प्रार्थे महाराज। सत्यम् अमात्यवर, दिव्य विभूतिनां पार्थिवे पञ्चत्वं गतेऽपि अमृतानि यशश्शरीराणि इति सत्यमेव भवतो वचनम्। प्रियसुहृदः कालिदास, तव पार्थिवस्य अग्निसात्करणपूर्वम् अहं प्रतिजानामि यत् तव काव्यपरम्परा अस्माभिः अक्षुण्णतया अस्मिन् प्रदेशेऽपि प्रवर्तयिष्यते इति। एतदेव मे जीवितकार्यं भविष्यसि। शिवास्ते दिव्याः पन्थानः सन्तु। किमिदानीं आशास्महे महाराज? अमात्य, कालिदासपद्धतिम् अनुसृत्यम् अहमपि जानकीहरणनामकाव्यं रचयिष्यामि। शाप प्रभाविन किल स्वपत्न्या मृत्युसरे कवि कालिदास रत्नोपम काव्य संपदा यश शरीरेण चिराय जीवे प्रसाद माधुर्य गुण गुणाढ्य चराचरम यात्र स्वत्करोमि। कालिदासः
Bye.